शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु श्रीगुरुभ्यो नमः ॐ प्रातरग्निं प्रातरिन्द्रम् हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुतरुद्रम् हुवेम प्रातर्जितम् भगमुग्रम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आद्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षेत्याह भगप्रणेतर्भगसत्यराधो भगे माम् धियमुदपादन्नः भगप्रणो जनययोभिरश्वैर्भगप्रन्नृभिन्नृवन्तस्याम उदेदानीम् भगवन्तस्यामोत प्रविद्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयम् देवानाम् सुमतो स्याम भग एव भगवास्तु देवास्तेन वयम् भगवन्तस्याम तन्त्वा भगसर्वयुज्यो हवीति सनो भगपुर एता भवेह ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् तत् सवितुः वरेण्यं भर्गः देवस्य धीमहि धियः यः नः प्रचोदयादिति प्रचोदयात् तत्सवितुः सवितुर्वरेण्यं वरेण्यं भर्गः भर्गो देवस्य धीमहि धीमहीति धीमहि धियो यः यो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् तत्सवितुस्तत्तत्सवितुः सवितुर्वरेण्यं वरेण्यं सवितुः सवितुर्वरेण्यं वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गः भर्गो देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य धीमहि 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 धियो यो यो धियो धियो यः यो नो यो नः नः प्रचोदयात् प्रचोदयात् नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् तत्सवितुस्तत्तत्सवितुर्वरेण्यं वरेण्यं सवितुस्तवितुर्वरेण्यं वरेण्यं वरेण्यं सवितुर्वरेण्यं भर्गो भर्गो वरेण्यं सवितुर्वरेण्यं भर्गः वरेण्यं
भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि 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 धियो यो यो धियो धियो यो नो नो यो धियो धियो यो नः यो नो नो यो नः प्रचोदयात् प्रचोदयात् नो यो नः प्रचोदयात् नः प्रचोदयात् प्रचोदयात् नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अतो वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येकम्